हर हर नमः पार्वतीपतये सद्गुरु स्वामिनः ओम अता त्रिरुद्राध्याय प्रश्न महामंत्रस्य अघोर ऋषिः अनुष्टुप् संकर्षणसु दोषावादित्य परमपुरुषस्त्वयेष रुद्रो देवता तमः शिवायेति बीजं शिवतरायेति शक्तिः महादेवायेति कीलकं श्रीशाम्ब सदाशिवप्रसाद सिद्ध्यर्थे जपे विनियोगः अग्निहोत्रात्मने अंगुष्ठाभ्यां नमः दर्शपूर्णमासात्मने दर्जनीभ्यां नमः चातुर्मास्यात्मने मध्यमाभ्यां नमः निरूढपशुबन्धात्मने अनामिकाभ्यां नमः ज्योतिष्टोमात्मने कनिष्ठिकाभ्यां नमः सर्वकृत्वात्मने करतलकरपृष्ठाभ्यां नमः अग्निहोत्रात्मने हृदयाय नमः दर्शपूर्णमासात्मने शिरसे स्वाहा चातुर्मास्यात्मने शिखायै वषटे निरूढपशुबन्धात्मने कवचायुः ज्योतिष्टोमात्मने नेत्रत्रयाय वौषटे सर्वकृत्वात्मने अस्त्राय फटे भूर्भुवस्वरोमदिग्बन्धः ध्यानम् आपातालनभस्तलान्त भुवन ब्रह्माण्डमाविस्फुरत् ज्योतिस्फाटिकलिङ्गमौलिविलसत्पूर्णेन्दुवान्तामृतैः हस्तोकाप्लुतमेकमीशमनिशं रुद्रानुवाकाञ्जपन् ध्याये दीप्सितसिद्धये त्रोपदं विप्रविषिञ्चेत् शिवम् ब्रह्माण्डव्याप्तदेहावसुतैर्मरुजाभास भुजङ्गैः कंठे काला कबर्धा कलित शशिकला चंडको दंडहस्ताः द्रक्षा रुद्राक्षमाला प्रकृतिभवा शंभवा मूर्तिभेदाः रुद्राग्रे रुद्रसूक्त प्रकृतिभवान् प्रयच्छन्तु सौख्यम् शन्तमे मयत्तमे प्रियञ्चमे कामश्च मे सोमनसश्च मे भद्रञ्च मे श्रेयश्च मे वस्यश्च मे यशश्च मे भगश्च मे द्रविणञ्च मे किन्ताच मे धर्ताच मे क्षेमश्च मे धृतिश्च मे विश्वञ्च मे संविच्च मे ज्ञात्रञ्च मे सोच्च मे प्रसोच्च मे वीरञ्च मे लयश्च मरुतञ्च मे मृतञ्च मे यक्ष्मञ्च मे नमयुच्च मे जीवातुश्च मे दीर्घायुत्वञ्च मे न मित्रञ्च मे भयञ्च मे शुगञ्च मे शगनञ्च मे सूषा च मे सुधिरञ्च मे ओम शान्ति शान्ति शान्तिः। ओम नमो भगवते रुद्राय नमस्ते रुद्रमन्यवभूतो तैषवे नमः नमस्ते अस्तधन्वने बाहुभ्यामुदते नमः या तैषशिवतमा शिवं बभोवते धनुः शिवासरव्या या तवतया नो रुद्रमणय या ते रुद्रशिवा कनोरघोरा पापकाशिनी तया नस्तलवासन्तमया गिरिशन्दापिजाकशीः यामिषुङ्गिरस अन्तस्ते भवर्षस्तवे शिवाङ्गिरत्रताङ्गरमाहिगुंसे पुरजञ्जगते शिवेन वचसा त्वा गिरिशाच्छावतामसि यथा न सर्वमिथ्यगलयक्ष्मगं सुमना असत् अद्य वोचति भक्ताः प्रथमो देव्यो भृगे अहेकश्च सर्वाञ्जं भयं सर्वाश्च यातु धान्यः असौख्यस्ताम्रो अर्णवत बभ्रस्वमङ्गलः ते चेमागं रुद्रा अभिदा चक्षुश्रुता सहस्रतो वैशाखं हेडयीमहे असव्यावसर्पति नीलग्रीवो विलोहितः उदैनं गोपा अदृषन्नदहार्यः उदैनं विश्वा भूतानि सदृष्टामृडयातिनः नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मेढुषे अथो ये अस्य धत्वानो हन्तेभ्यो अपरन्नमः प्रमञ्च धन्वनस्पभयो रात्रियोर्ज्या याश्च ते हस्तैषवः पराता भगवो वप अवतत्य धनस्वकं सहस्राक्षशतेषु ते निषेर्हर्याणामुखा शिवो न सुमना भव वीक्ष्यं धनः कपर्दिनो विशल्यो बाणवागम् उत अनेषण्णस्येषव आभुरस्य निषङ्गसिः याते हेतुर्मे दुष्टवहस्ते बभूवते धनुः
तयास्मान् विश्वरस्मयक्ष्मया परिभुज नमस्ते अस्त्वायुधायानादताय तृष्णवे उभाभ्यामुदते नमो बाहुभ्यां तव धन्वने परिते धन्वनो हेतिरस्माविणक्त विश्वतः अथो धृतवारे अस्मन्निधेयितम् नमो हिरण्यबाहवे सेनान्ये दिशाञ्जपटये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पटये नमो नमः सस्मिञ्जराय त्विषीमदेवथीनां पटये नमो नमो बभ्रशाय व्याधिनेन्नान् पटये नमो नमो हरिकेशायोपवीतिने पुष्टानां पटये नमो नमो भवस्तहेत्यै जगदां पटये नमो नमो रुद्राय ददाविने क्षेत्राणां पटये नमो नमः सूताय हन्त्याय वनानां पतये नमो नमो रोहिताय स्थपतये वृक्षाणां पतये नमो नमो मन्त्रिणे वाणिजाय कक्षाणां पतये नमो नमो भवन्तये वारवस्कृतायूषधीनां पतये नमो नमो उच्चैर्घोषाय ग्रन्थयते पत्नीनां पतये नमो नमः कृष्णवीताय धावते सत्वना पतये नमः नमः सहमानाय निव्याधिन व्याधिनीन पतये नमो नमः खगोभाय निषङ्गिणे स्तेनान पतये नमो नमो निषङ्गिण इषिधिमते तस्कराणां पतये नमो नमो वञ्चते परिवञ्चते अस्तायूनां पतये नमो नमो निचेरवे परिचरायारण्याणां पतये नमो नमः सृगाविभ्यो जिगागं सद्भ्यो मुष्टतां पतये नमो नमो सिमभ्यो नक्तञ्जरभ्यः प्रगन्धानां पतये नमो नमो उष्णीषिणे गिरिजराज कुलिञ्जानां पतये नमो नमः ईशमभ्यो धन्वाभिभ्यश्चवो नमो नमः आतन्वानेभ्यः प्रतिदधानेभ्यश्चवो नमो नमः आयक्षभ्यो विशदभ्यश्चवो नमो नमोऽस्यभ्यो विद्यभ्यश्चवो नमो नमः आसीनेभ्यः शयानेभ्यश्चवो नमो नमः स्मभ्यो जाग्रद्भ्यश्चवो नमो नमस्तिष्ठभ्यो धावद्भ्यश्चवो नमो नमः सभाभ्यश्चवो नमो नमः अश्वेभ्योऽस्मभ्यश्चवो नमः नमः आव्याधिनेभ्यो विविद्यन्तेभ्यश्चवो नमो नमः उगनाभ्यस्तृगम्हरेभ्यश्चवो नमो नमो कृच्छेभ्यो कृच्छबलिभ्यश्चवो नमो नमो व्रातेभ्यो व्रातबलिभ्यश्चवो नमो नमो गणेभ्यो गणबलिभ्यश्चवो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्चवो नमो नमो महद्भ्यः क्षुल्लकेभ्यश्चवो नमो नमो रथेभ्यो रथेभ्यश्चवो नमो नमस्तेनाभ्यः सेनानिभ्यश्चवो नमो नमः क्षत्रभ्यः सङ्ग्रहेत्रभ्यश्चवो नमो नमः तक्षभ्यो रथकारेभ्यश्चवो नमो नमः कुलालेभ्यः कर्मारेभ्यश्चवो नमो नमः पुञ्जिष्टेभ्यो निषादेभ्यश्चवो नमो नमः विषगद्भ्यो दण्डगद्भ्यश्चवो नमो नमो मृगयभ्यश्चवो नमो नमः स्वभ्यस्मपदिभ्यश्चवो नमः नमो भवाय च रुद्राय च नमः शर्वाय च पशुपतये च नमो नीलग्रीवासितकण्ठाय च नमः कपर्दिने च युक्तकेशाय च नमः सहस्राक्षाय च सदधन्वने च नमो गिरसाय च समवेक्षाय च नमो मेरुष्टमाय चेषमदे च नमो ह्रस्वाय च वामनाय च नमो बृहते च वर्षीयसे च नमो वृद्धाय च संवर्धने च नमो अग्र्याय च प्रथमाय च नमः आशवेजाजिराय च नमः सीप्याय च नमः पूर्व्याय च वस्वन्याय च नमः स्रोतस्याय च दीप्त्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय नमो मध्यमाय च बगल्भाय च नमो जगण्याय च बद्धय नमः सोऽभ्याय च प्रतिसर्याय च नमो याम्याय च क्षेम्याय च नमो उर्वर्य खल्याय च नमः श्लोक्याय च वसान्याय च नमो वन्याय च कक्षाय च नमः श्रवाय च प्रदश्रव नमः आशुषेणाय च सुरथाय च नमः शूराय च वविन्धत् नमो वर्मिणे च वरोथिने च नमो बिल्मिने च कवचिने च नमः श्रुताय च श्रुतसेनाय च नमो दन्दुभ्याय च हनन्याय च नमो तृष्णवे च प्रमर्साय च नमो दूताय च प्रहिताय च नमो निषङ्गिणे च शुद्धिमते च नमस्तेक्ष्णे च चायुधिने च नमः स्वायुधाय च सुदधन्वने च नमः श्रुत्याय च पथ्याय च नमः काट्याय च नेप्य
नमः सोत्याय च सरस्याय च नमो नाप्याय च वै सन्ताय नमः कोप्याय च वट्याय च नमो वर्ष्याय च नमो मेघ्याय च विद्युद्य नमः ईद्रियाय च तप्याय च नमो वात्याय च रेष्म्याय च नमो वास्तव्याय च वास्तवाय च नमः सोमाय च रुद्राय च नमस्ताम्राय च अरुणाय च नमः शङ्काय च पशुपदये च नमः उग्राय च भीमाय च नमो अग्रेवताय च दूरेवताय च नमो हन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः शम्भवे च मयोभवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतरा नमस्तीर्थ्याय च कुल्याय च नमः पार्याय च वार्य नमः प्रतरणाय चोत्तरणाय च नमः आचार्याय च लाद्याय च नमः सत्याय च फेण्याय च नमस्कृत्याय च प्रभात्याय च नमः ईरिण्याय च प्रवथ्याय च नमः हिगंशिलाय च क्षयनाय च नमः कपर्दिने च पुलस्तये च नमो गोष्ठ्याय च गृह्य नमस्तल्प्याय च गेह्याय च नमः काट्याय च गह्वरेष्टाय च नमो आहृतय्याय च निवेष्ट्याय नमः पागं सव्याय च रजस्याय च नमः शुष्याय च नमो लोप्याय चोलप्याय च नमो ऊर्व्याय च सूर्व्याय च नमः पर्याय च वर्णसत्याय च नमो भगरमाणाय च विघ्नते च नमः क्षिरते च प्रक्षिरते च नमो वह्किरिकेभ्यो देवानागुंहृतयेभ्यो नमो विक्षिण्णकेभ्यो नमो विच्छिन्वक्केभ्यो नमो निरतेभ्यो नमः आमीवक्केभ्यः द्रापे अन्धस्पदे दरिद्रनीललोहित येषाम् पुरुषाणामेषाम् पशूनाम् माभेरमारोमो येषाम् किञ्चनाममते याते रुद्रशिवा तनो शिवा विश्वाह भेषजी शिवा रुद्रस्य भेषजी तया नो मृडजीवसे इमागम् रुद्राय तपसे कपर्दिने क्षयद्वीराय प्रभरामहे मतिम् यथा नः समसद्विपते चतुष्पदे विश्वम् पुट्टम् ग्रामे अस्मिन्ननातुरम् मृडानो रुद्रोतनो मयस्ते क्षत्वीराय नमसा विधेमते यश्चञ्जयोष्टमरुरायते पिता तस्यामतमरुद्रप्रणीतौ मानो महान्तमदमानो अर्भहम् मानवुक्षन्तमदमानवुक्षितम् मानावधे पितरम् मोदमातरम् प्रियामानस्तनवो रुद्रवीरुषः मानस्तोकेतनये मान आयुषि मानो घोषमानो अस्ते शरीरषः वीरान्मानो रुद्रभावितो बधीर्हविष्मन्तो नमसा विधेमते आरात्ते गोघ्नवोदवो शक्ने क्षयद्वीराय सुन्नमस्मेते अस्तु रक्षा च नो अधिदेव प्रोह्यधानः सर्म यच्छत् स्वहस्ततङ्गत्तसदय्यवाणम् मृगण्ण भीमहस्तमुग्रम् मृडाचरित्रे रुद्रस्तवाणो अन्यन्ते अस्मिन्निव पन्तु सेनाः परिणो रुद्रस्य हेतर्वणत्वपरिद्वेषस्य दुर्मतिर्घायो अवस्थिरा भगवद्भस्तनिष्टमेढ्भस्तोकायतनयाय मडय मेढुष्टमशिवदमशिवो नः समना भव परमे वृक्षायुधण्डिधाय कृतं वसान आचरपिनागं बिभ्रतागहि विकीर्त विलोहित नमस्ते अस्तु भगवः यास्ते सहस्रकं हेतयोऽन्यमस्मिन्निव पन्तकाः सहस्राणि सहस्रता बाहवस्तव हेतयः तासामीशानो भगवः पराचीना मुखाकृति सहस्राणि सहस्रशो ये रुद्रा अधिभूम्या तेषागुं सहस्रयोजनेव धन्वानि धन्मसि अस्मिन् महत्यर्णवे तरिक्षे भवाधि नीलग्रीवाशितिकण्ठा सर्वा अथ क्षमाचराः नीलग्रीवाशितिकण्ठादिवगम् रुद्रापश्रुताः ये वृक्षे सस्मिञ्जरा नीलग्रीवा विलोहिताः ये भूतानामधिपतयो विशिकासकवर्दिनः ये अन्येषु विविध्यन्ति पात्रेषु बदोजनान् ये पथाम्बरक्षैलभृदायभ्युदः ये तीर्थानि प्रथन्त्रिकावन्तो निषङ्गिणः एतावन्तश्च भूयागुंशश्च दिशो रुद्रावितस्थिरे तेषागुं सहस्रयोजनेव धन्वानि धन्वसि
नमो रुद्रेभ्यो ये पृथिव्या येऽन्तरिक्षे ये दिविगेषामण्डं वातो वरुणमिषमस्तेभ्यो न स प्राचीर्दश दक्षिणादश प्रतीचीर्दशोदीचीर्दशोर्द्वास्तेभ्यो नमस्ते नामडयं ददयं विष्णोयश्च नोद्वेडितं भोजं भेदधामि त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् अग्ना विष्णा सजोष सेमावर्धन्त वाङ्गिरः जम्नेर्वाजेभिरागतम् वासश्च मे प्रसवश्च मे प्रयतिश्च मे प्रसृतिश्च मे धेतुश्च मे कृतुश्च मे परश्च मे लोकश्च मे श्रावश्च मे श्रुतिश्च मे ज्योतिश्च मे सुभश्च मे प्राणश्च मे पाणश्च मे व्यानश्च मे सुश्च मे चित्तञ्च म आधीतञ्च मे वाक्च मे मनश्च मे चक्षुश्च मे श्रोत्रञ्च मे चक्षश्च मे बलञ्च म ओजश्च मे सहश्च म आयुश्च मे जरा च म आत्मा च मे तनूश्च मे सर्व च मे वर्म च मेऽङ्गानि च मे स्थान च मे परोगं च मे शरीराणि च मे ओम शान्ति शान्ति शान्तिः।